श्रीमद्वाल्मीकि रामायणं युद्धकाण्डं प्रथमसर्गः। श्रुत्वा हनुमतो वाक्यं यथावत् अभिभाषितं रामः प्रीतिसमायुक्तः वाक्यमुत्तरमब्रवीत्। कृतं हनुमता कार्यं सुमहद्भुवि दुर्लभं मनसा अपि यद् अन्येन न शक्यं धरणीतले न हि तं परिपश्यामि यः तरेत महोदधिम् अन्यत्र गरुडात् वायोः अन्यत्र च हनुमतः देवदानवयक्षाणां गन्धर्व उरगरक्षसाम् अप्रदृश्यां पुरीं लङ्कां रावणेन सुरक्षितां प्रविष्टः सत्त्वमाश्रित्य जीवन् को नाम निष्क्रमेत् को विशेत सुदुरादर्शां राक्षसैश्च सुरक्षितां यो वीर्यबलसम्पन्नः न समः स्यात् हनुमतः भृत्यकार्यं हनुमता सुग्रीवस्य कृतं महत् एवं विधाय स्वबलं सदृशं विक्रमस्य च यो हि भृत्यः नियुक्तः सन् भर्त्रा कर्मणि दुष्करे कुर्यात् तद् अनुरागेण तम् आहुः पुरुषोत्तमं यो नियुक्तः परं कार्यं न कुर्यात् नृपतेः प्रियं भृत्यः युक्तः समर्थश्च तम् आहुः मध्यमं नरं नियुक्तः नृपतेः कार्यं न कुर्यात् यः समाहितः भृत्यः युक्तः समर्थश्च तम् आहुः पुरुष अधमं तत् नियोगे नियुक्तेन कृतं कृत्यं हनुमता न च आत्मा लघुतां नीतः सुग्रीवश्चापि तोषितः अहं च रघुवंशश्च लक्ष्मणश्च महाबलः वैदेह्याः दर्शनेन अद्य धर्मतः परिरक्षिताः इदं तु मम दीनस्य मनोभूयः प्रकर्षति यदिह अस्य प्रिय आख्यातुः न कुर्मीत् सदृशं प्रियं एष सर्वस्वभूत अस्तु एष सर्वस्वभूतस्तु परिष्वङ्गः हनुमतः मया कालमिमं प्राप्य दत्तः तस्य महात्मनः इत्युक्त्वा प्रीतिहृष्टाङ्गः रामः तं परिशस्वजे हनुमन्तं कृत आत्मानं कृतकार्यम् उपागतं ध्यात्वा पुनरुवाच इदं वचनं रघुसत्तमः हरिणामीश्वरस्यापि सुग्रीवस्य उपशृण्वतः सर्वथा सुकृतं तावत् सीतायाः परिमार्गणं सागरं तु समासाद्य पुनर्नष्टं मनो मम कथं नाम समुद्रस्य दुष्पारस्य महाअम्बसः हरयः दक्षिणं पारं गमिष्यन्ति समागताः यद्यपि एष तु वृत्तान्तः वैदेह्याः गतितो मम समुद्रपारगमने हरीणां किम् इव उत्तरम् इत्युक्त्वा शोकसम्भ्रान्तः रामः शत्रुनिबर्हणः हनुमन्तं महाबाहुः ततो ध्यानमुपागमत् इत्यार्षे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे प्रथमसर्गः। सीतारामाभ्यां नमः। द्वितीयसर्गः। तं तु शोकपरिद्योनं रामं दशरथात्मजम् उवाच वचनं श्रीमान् सुग्रीवः शोकनाशनं किं त्वया तप्यते वीर यथा अन्यः प्राकृतः तथा मा एवं भूः त्यज सन्तापं कृतघ्न इव सौहृदं सन्तापस्य च ते स्थानं न हि पश्यामि राघव प्रवृत्तौ उपलब्धायां ज्ञाते च निलये रिपोः मतिमान् शास्त्रवित् प्राज्ञः पण्डितश्च असि राघव त्यज इमां प्राकृतां बुद्धिं कृतात्मा इव दूषिणीं समुद्रं लङ्घयित्वा तु महानक्रसमाकुलं लङ्कामारोहयिष्यामः हनिष्यामश्च ते रिपुं निरुत्साहस्य दीनस्य शोकपर्याकुल आत्मनः सर्वार्था व्यवसीदन्ति व्यसनं च अधिगच्छति इमे शूराः समर्थाश्च सर्वतो हरियुतपाः त्वत्प्रियार्थं कृत उत्साहाः प्रवेष्टुमपि पावकम् येषां हर्षेण जानामि तर्कश्चापि दृढो मम विक्रमेण सम् आनेष्ये सीतां हत्वा यथा रिपुं रावणं पापकर्माणं तथा त्वं कर्तुमर्हसि सेतुरत्र यथा बध्येत यथा पश्येव तां पुरीं तस्य राक्षसराजस्य तथा त्वं कुरु राघव दृष्ट्वा तां पुरीं लङ्कां त्रिकूटशिखरे स्थितां हतं च रावणं युद्धे दर्शनात् अवधारय अबुद्ध्वा सागरे सेतुं घोरे च वरुणालये लङ्कां न मर्दितुं शक्या स इन्द्रैरपि सुरासुरैः सेतुबन्धः समुद्रे च यावत् लङ्का समीपतः सर्वं तीर्णं च मे सैन्यं जितम् इति उपधारय इमे हि समरे वीराः हरयः कामरूपिणः तद् अलं विक्लवां बुद्धिं राजन् सर्वार्थनाशिनीं पुरुषस्य हि लोके अस्मिन् शोकः शौर्य अपकर्षणः यत्तु कार्यं मनुष्येन शौटीर्यम् लम्ब्यतां तद् अलङ्करणाय एव कर्तुः भवति सत्वरम् अस्मिन् काले महाप्राज्ञ सत्त्वम् आतिष्ठ तेजसा
शूराणां हि मनुष्याणां तद्विदानां महात्मनां विनष्टे वा प्रनष्टे वा शोकः सर्वार्थनाशनः तत्त्वं बुद्धिमतां श्रेष्ठः सर्वशास्त्रार्थकोविदः मद्विदैः सचिवैः दशार्धम् अरिं जेतुं समर्हसि न हि पश्यामि अहं कञ्चित् त्रिषु लोकेषु राघव गृहीतधनुषः यस्ते तिष्ठेत् अभिमुखोरणे वानरेषु सम् आसक्तं न ते कार्यं विपत्स्यते अचिरात् द्रक्ष्यसे सीतां तीर्त्वा सागरमक्षयं तदलं शोकमालभ्य क्रोधमालम्ब भूपते निश्चेष्टा क्षत्रियाः मन्दाः सर्वे चण्डस्य बिभ्यति लङ्घनार्थं च घोरस्य समुद्रस्य नदीपतेः सः अस्माभिः इह उपेतः सूक्ष्मबुद्धिः विचारय लङ्घिते तत्र तैः सैन्यैः जितमित्येव निश्चिनु सर्वं तीर्णं च मे सैन्यं जितम् इति अवधार्यताम् इमे हि हरयः शूराः समरे कामरूपिणः तान् हरीन् विदमिष्यन्ति शिलापादपवृष्टिभिः कथञ्चित् परिपश्यामि लङ्घितं वरुणालयं हतम् इत्येव तं मन्ये युद्धे शत्रुनिबर्हण किमुक्त्वा बहुधा चापि सर्वथा विजयी भवान् निमित्तानि च पश्यामि मनो मे सम्प्रहृष्यति इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ययुद्धकाण्डे द्वितीयः सर्गः सीतारामाभ्यां नमः। तृतीयः सर्गः सुग्रीवस्य वच श्रुत्वा हेतुमत्परम अर्थवत् प्रतिजग्राह काकुत्स्थः हनुमन्तमत अब्रवीत् तपसा सेतुबन्धेन सागर उत्शोषणे च सर्वथा अपि समर्थो अस्मि सागरस्य अस्य लङ्घने कति दुर्गाणि दुर्गाया लङ्कायाः तद्ब्रवीष्व मे ज्ञातुमिच्छामि तत्सर्वं दर्शनादिव वानर बलस्य परिमाणं च द्वारदुर्गक्रियामपि गुप्तिर्कर्म च लङ्कायाः रक्षसां सदनानि च यथा सुखं यथावच्च लङ्कायाम् असि दृष्टवान् सर्वम् आचक्ष्व सत्त्वेन सर्वथा कुशलो हि असि श्रुत्वा रामस्य वचनं हनुमान् मारुतात्मजः वाक्यं वाक्यविदां श्रेष्ठः रामं पुनरत अब्रवीत् श्रूयतां सर्वमाख्यास्ये दुर्गकर्म विधानतः गुप्तापुरी यथा लङ्का रक्षिता च यथा बलैः राक्षसाश्च यथा स्निग्धाः रावणस्य च तेजसा परां समृद्धिं लङ्कायाः सागरस्य च भीमतां विभागं च बलवोगस्य निर्देशं वाहनस्य च एवमुक्त्वा कपिश्रेष्ठः कथयामास तत्त्वतः हृष्टप्रमुदिता लङ्का मत्तद्वीपसमाकुला मगधीरथसम्पूर्णा रक्षोगणनिषेविता दृढबद्धकपाटानि महापरिगवन्ति च चत्वारिं विपुल अन्यास्या द्वाराणि सुमहान्ति च तत्रेषु उपलत् यन्त्राणि बलवन्ति महान्ति च आगतं प्रतिसैन्यं तैः तत्र प्रतिनिवार्यते द्वारेषु संस्कृता भीमाः काल आयसमयाशिताः शतशः रुचिता वीरैः शतज्ञः रक्षसां गणैः सवर्णस्तु महान् तस्याः प्राकारे दुष्प्रदर्शनः मणिविद्रुमवैडूर्यमुक्ता विरचित अन्तरः सर्वतश्च महाभीमाः शीततोया महाशुभाः अगाधा ग्राहवत्यश्च परिका मीनसेविताः द्वारेषु तासां चत्वारः सङ्क्रमाः परम आयताः यन्त्रैः उपेता बहुभिः महद्भिः ग्रहपङ्क्तिभिः त्रायन्ते सङ्क्रमाः तत्र परसैन्यागते सति यन्त्रैस्तैः अवकीर्यन्ते परिकासु समन्ततः एकस्तु अकम्प्यः बलवान् सङ्क्रमः सुमहादृढः काञ्चनैर्बहुभिः स्तम्भैः वेदिकाभिः शोभितः स्वयं प्रकृतिम् आपन्नः युत्सु रावणः उत्थितश्च अप्रमत्तश्च बलानाम् अनुदर्शने लङ्का पुनर्निरालम्बा देवदुर्गा भयावहा न अदेयं पार्वतं वा अन्यं कृत्रिमं च चतुर्विधम् नादेयं पार्वतं वान्यं कृत्रिमं च चतुर्विधं स्थितापारे समुद्रस्य दूरपारस्य राघव नौपश्च अपि नास्ति अत्र निरुद्देशश्च सर्वतः शैलाग्रे रचिता दुर्गा सा पूः देवपुरोपमा वाजिवारणसम्पूर्णा लङ्का परमदुर्जया परिकाश्च
शतज्ञश्च यन्त्राणि विविधानि च शोभयन्ति पुरीं लङ्कां रावणस्य दुरात्मनः अयुतं राक्षसाम् अत्र पूर्वद्वारं समाश्रितं शूलहस्ताः दुरादर्शाः सर्वे खड्ग अग्रयोधिनः नियुतं राक्षसाम् अत्र दक्षिणद्वारमाश्रितं चतुरङ्गेण सैन्येन योधाः तत्रापि अनुत्तमाः प्रयुतं राक्षसाम् अत्र पश्चिमद्वारमाश्रितं चर्मखड्गधराः सर्वे तथा सर्वाः अस्त्रकोविदाः न्यर्बुदं राक्षसाम् अत्र उत्तरद्वारमाश्रितं रतिनश्च अश्ववाहाश्च कुलपुत्राः सुपूजिताः शतशः अथ सहस्राणि मध्यमं स्कन्दमाश्रिताः यातुदानाः दुरादर्शाः स अग्रकोटिश्च रक्षसां ते मया सङ्क्रमा भग्नाः परिकाश्च अवपूरिताः दग्धा च नगरी लङ्का प्राकारश्च अवसादिताः बल एकदेशः क्षपितः राक्षसानां महात्मनां येन केन तु मार्गेण तराम वरुणालयं हता इति नगरी लङ्का वानरैरुपधार्यताम् अङ्गदः विविधः मैन्दः जाम्बवान् पनसः नलः नीलः सेनापतिश्चैव बलशेषेण किं तव प्लवमाना हि गत्वा तं रावणस्य महापुरीं स पर्वतवनां भित्त्वा स कातां च स तोरणां स प्राकारां स भवनाम् आनयिष्यन्ति राघव एवमाज्ञापय क्षिप्रं बलानां सर्वसङ्ग्रहं मुहूर्तेन तु युक्तेन प्रस्थानम् अभिरोचय। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे तृतीयः सर्गः। सीतारामाभ्यां नमः। चतुर्थः सर्गः। श्रुत्वा हनुमतः वाक्यं यथावद् अनुपूर्वशः ततो अब्रवीत् महातेजा रामः सत्यपराक्रमः यन्निवेदयसे लङ्कां पुरीं भीमस्य रक्षसः क्षिप्रमेनां वदिष्यामि सत्यमेतद् ब्रवीमि ते अस्मिन् मुहूर्ते सुग्रीव प्रयाणमभिरोचय युक्तः मुहूर्ते विजये प्राप्तो मध्यं दिवाकरः सीतां हृत्वा तु तद्यातु क्व असौ यास्यति जीवितः सीता श्रुत्वा अभियानं मे आशां येष्यति जीविते जीवित अन्ते अमृतं सृष्ट्वा पीत्वा अमृतम् इव आतुरः उत्तरा फल्गुनी हि अद्य श्वस्तु हस्तेन योक्ष्यते अभिप्रयाम सुग्रीव सर्व अनीकसमावृताः निमित्तानि च पश्यामि यानि प्रादुर्भवन्ति वै निहत्य रावणं सीतामानयिष्यामि जानकी उपरिष्टात् हि नयनं स्फुरमाणम् इमं मम विजयं सम् अनुप्राप्तं शंसतीव मनोरथं ततो वानरराजेन लक्ष्मणेन सुपूजितः उवाच रामः धर्मात्मा पुनरपि अर्थकोविदः अग्रे यातु बलस्यास्य नीलः मार्गम् अवेक्षितुम् वृतः शतसहस्रेण वानराणां तरस्विनां फलमूलवता नील शीतकाननवारिणः पथा मधुमथा च आशु सेनां सेनापतेनय दूषयेयुः दुरात्मानः पति मूलफलोदकं रक्षसाः पति रक्षेताः तेभ्यस्त्वं नित्यम् उद्यतः निम्नेषु वनदुर्गेषु वनेषु च वनौकसः अभिप्लुत्य अभिपश्येयुः परेषां निहितं बलं यत्तु फल्गो बलं किञ्चित् तद् अत्र एव उपपाद्यताम् एतद् हि कृत्य घोरं नख विक्रमेण प्रयुञ्जतां सागरवोगनिवं भीमम् अग्र अनीकं महाबलाः कपि सिंहाः प्रकर्षन्तु शतशः अथ सहस्रशः गजश्च गिरिसंकाशः गवयश्च महाबलः गवाच्च च अग्रतः यातो गवां दृप्तैव ऋषभः यातो वानरवाहिन्या वानरः प्लवतां पतिः पालयन् दक्षिणं पार्श्वं ऋषभः वानरर्षभः गन्धहस्तीव दुर्दर्शः तरस्वी गन्धमादनः यातो वानरवाहिन्याः सभ्यं पार्श्वम् अधिष्ठितः यास्यामि बलमध्ये अहं बलओगम् अभिहर्षयन् अधिरुह्य हनुमन्तम् ऐरावतमिव ईश्वरः अङ्गदेन एष संयातो लक्ष्मणश्च अन्तकोपमः
अन्तकोपमः सार्वभौमेन भूतेशः द्रविण अधिपतिः यथा जाम्बवांश्च सुषेणश्च वेगदर्शी च वानरः ऋक्षराजः महाबाहुः कुक्षिं रक्षन्तु ते त्रयः राघवस्य वच श्रुत्वा सुग्रीवः वाहिनीपतिः व्याधिदेशमहावीर्यः वानरान् वानरर्षभः ते वानरगणाः सर्वे समुत्पत्य महोजसः गुहाभ्यः शिखरेभ्यश्च आशु पुप्लुविरे तदा ततो वानरराजेन लक्ष्मणेन स पूजितः जगाम रामः धर्मात्मा स सैन्यः दक्षिणां दिशं शतैः शतसहस्रैश्च कोटिभिश्च अयुतैरपि तं यान्तम् वारणाभैश्च हरिभिः ययौ परिवृतः तदा तं यान्तम् अनुयान्ति सा महती हरिवाहिनी हृष्टाः प्रमुदिताः सर्वे सुग्रीवेणापि पालिताः आप्लवन्तः प्लवन्तश्च गर्जन्तश्च प्लवङ्गमाः क्ष्वेलन्तः निनदन्तश्च जग्मुः वै दक्षिणां दिशं भक्षयन्तः सुगन्धीनि मधूनि च फलानि च उद्वहन्तः महावृक्षान् मञ्जरी पुञ्जधारिणः अन्योन्यं सहसा दृप्ता निर्वहन्ति क्षिपन्ति च पतन्तश्च उत्पतन्ति अन्ये पातयन्ति अपरे परान् रावणः नः निहन्तव्यः सर्वे च रजनीचराः इति गर्जन्ति हरयः राघवस्य समीपतः पुरस्तादृषभः नीलः वीरः कुमुदः एव च पन्थानं शोधयन्ति स्म वानरैर्बहुभिः सह मध्ये तु राजा सुग्रीवः रामो लक्ष्मण एव च बलिभिः बहुभिः भीमैः वृतः शत्रुनिबर्हणः हरिः शतबलिवीरः हरिः शतबलिः वीरः कोटिभिः दशाभिः वृतः सर्वाम् एकः हि अवष्टभ्य ररक्ष हरिवाहिनी कोटिशतपरिवारः केसरी पनसः गजः अर्कश्च बहुभिः पार्श्वम् एकं तस्य अभिरक्षति सुषेणः जाम्बवां शैवरुक्षैः बहुभिः आवृतौ सुग्रीवं पुरतः कृत्वा जगनं संरक्षतुः तेषां सेनापतिः वीरः नीलः वानरपुङ्गवः सम्पतन् प्लवतां श्रेष्ठः तद्बलं पर्यवारयन् धरीमुखः प्रजङ्गश्च जम्बो अथ रभसः कपिः सर्वतश्च ययुः वीराः त्वरयन्तः प्लवङ्गमान् एवं ते हर्षार्दूलाः गच्छन्ति बलदर्पिताः अपश्यन्त गिरिश्रेष्ठं सख्यं गिरिशतायुधं सरांसि च सुपुल्लानि तटकानि वराणि च रामस्य शासनं ज्ञात्वा भीमकोपस्य भीतवत् वर्जयन् नगर अभ्यासान् तथा जनपदान् अपि सागर ओघनिबं वीरं तद्वानरबलं महत् निससर्प महाघोरं भीमघोषम् इव अर्णवं तस्य दाशरथेः पार्श्वे शूराः ते कपिकुञ्जराः तूर्णमा पुप्लुवुः सर्वे सद् अश्वा इव चोदिताः कपिभ्याम् उह्यमानौ तौ शुशुभाते नरर्षभौ महद्भ्याम् इव सम्पृष्टौ ग्रहाभ्यां चन्द्रमास्करौ ततो वानरराजेन लक्ष्मणेन सुपूजितः जगाम रामः धर्मात्मा स सैन्यः दक्षिणां दिशं तम् अङ्गदगतः रामं लक्ष्मणः शुभया गिरा उवाच तं पूर्णार्थप्रतिभानवान् हृताम् अवाप्य वैदेहीं क्षिप्रं हत्वा च रावणं समृद्धार्थः समृद्ध अर्थाम् अयोध्यां प्रति यास्यसि महान्ति च निमित्तानि दिवि भूमौ च राघव शुभानि तव पश्यामि सर्वाणि एव अर्थसिद्धये अनुवाति शिवः वायुः सेनां मृदुहितः सुखः पूर्णवल्गुस्वराश्च इमे प्रवदन्ति महाद्विजाः प्रसन्नाश्च दिशः सर्वाः विमलश्च दिवाकरः उशना च प्रसन्न अर्चिः अनु त्वां भार्गवो गतः ब्रह्मराशिः विशुद्धश्च शुद्धाश्च परमर्षयः अर्चिष्मन्तः प्रकाशन्ते ध्रुवं सर्वे प्रदक्षिणं त्रिशङ्कुः विमलः भाति राजर्षिः स पुरोहितः पितामहः पुरा अस्माकम् इक्ष्वाकूणां महात्मनां विमले च प्रकाशेते विशाखे निरुपद्रवे नक्षत्रं परमं
अस्माकम् इक्ष्वाकूणां महात्मनां नैऋतं नैऋतानां च नक्षत्रम् अतिपीड्यते मूलः मूलवता स्पृष्टः धूम्यते धूमकेतुना सर्वं च एतद्विनाशाय राक्षसानाम् उपस्थितं काले कालगृहीतानां नक्षत्रं ग्रहपीडितं प्रसन्नाः सुरसाश्च आपः वनान्ति फलवन्ति च प्रमान्ति न अधिका गन्धाः यथा ऋतुकुसुमाद्रुमाः व्यूढानि कपिसैन्यानि प्रकाशन्ते अधिकं प्रभो देवानामिव सैन्यानि सङ्ग्रामे तारकामये एवमार्य समीक्षये तत् प्रीतः भवितुमर्हसि इति भ्रातरमाश्वास्य कृष्णः सौमित्रिः अब्रवीत् अथ आवृत्य महीं कृष्णां जगाम हरिवाहिनी रुक्षवानरशार्दूलैः नखदंशायुधैरपि कराग्रहैः चरणाग्रैश्च वानरैः उद्हतं रजः भीमम् अन्तर्ददे लोकं निवार्य सवितुः प्रभां स पर्वतवनाकाशं दक्षिणां हरिवाहिनी चादयन्ति ययौ भीमाः ध्याम् इव अम्बुदसन्ततिः उत्तरन्त्याश्च सेनायाः सततं बहुयोजनं नदीस्रोतांसि सर्वाणि सस्यन्दुः विपरीतवत् सरांसि विमल अम्बांसि द्रुमाकीर्णश्च पर्वतान् समानभूमिप्रदेशां च वनान्ति फलवन्ति च मध्येन च समन्ताच्च तिर्यक् च अधश्च आविशत् समावृत्य महीं कृष्णां जगाम महीचमूः ते हृष्टवदनाः सर्वे जग्मुः मारुतरंहसः हरयः राघवस्य अर्थे सम् आरोपितविक्रमाः हर्षं वीर्यं बल उद्रेकान् दर्शयन्तः परस्परं यौवन उत्सेकजात् दर्पात् विविधां चक्रुः अध्वनि तत्र केचित् द्रुतं जग्मुः उत्पेतश्च तथा अपरे केचित् किलिकिलां चक्रुः वानराः वनगोचराः प्रास्फोटयंश्च पुच्छानि सन्निजग्नुः पदानि अपि भुजान् विक्षिप्य शैलांश्च द्रुमान् अन्ये बभञ्जिरे आरोहन्तश्च शृङ्गानि गिरीणां गिरिगोचराः महानादान् प्रमुञ्चन्ति श्वेडाम् अन्ये प्रचक्रिरे ऊरुवेगैश्च ममृदुः लताजालानि अनेकशः जृम्भमाणाश्च विक्रान्ताः विचिक्रीडुः शिलाद्रुमैः ततः शतसहस्रैश्च कोटिभिश्च सहस्रशः वानराणां सुघोराणां श्रीमत्परिवृतामही सा स्म याति दिवारात्रं महती हरिवाहिनी प्रकृष्टमुदिताः सर्वे सुग्रीवेण अभिपालिताः वानराः त्वरिताः यान्ति सर्वे युद्ध अभिनन्दिनः प्रमोक्षयिषवः सीतां मुहूर्तं क्वापि न अवसन् ततः प्रादपसंवादं नानावनसमायुधं सख्यपर्वतमासाद्य वानराः ते सम् आरुहन् काननानि विचित्राणि नदीप्रसरणानि च पश्यन्नपि ययौ रामः सह्यस्य मलयस्य च चम्पकान् तिलकान् च्यूतान् अशोकान् सिन्धुवारकान् तिनिशान् करवीरांश्च भुञ्जन्ति स्म प्लवङ्गमाः अङ्कोलांश्च करञ्जांश्च प्लच्छन्यग्रोधपादपान् जम्बूक आमलकान् नीपान् भञ्जन्ति स्म प्लवङ्गमाः प्रस्तरेषु च रम्येषु विविधाः काननद्रुमाः वायुवेगप्रचलिताः पुष्पैः अवकिरन्ति तान् मारुतः सुखसंस्पर्शः वाति चन्दनशीतलः षट्पदैः अनुकूचद्भिः वनेषु मधुगन्धिषु अधिकं शैलराजस्तु धातुभिस्तु विभूषितः धातुभ्यः प्रसृतः रेणुः वायुवेगेन घट्टितः सुमहद् वानर अनीकं चादयामास सर्वतः गिरिप्रस्थेषु रम्येषु सर्वतः सम्प्रपुष्पिताः केतक्यः सिन्धुवाराश्च वासन्त्यश्च मनोरमाः माधव्यः गन्धपूर्णाश्च कुन्दगुल्माश्च पुष्पिताः चिरिबिल्वा मधुकाश्च बञ्जुला बकुलाः तथा रज्जकाः तिलकाश्चैव नागवृक्षाश्च पुष्पिताः चूतापाटलिकाश्चैव कोविदाराश्च पुष्पिताः मुचुलिन्दाः अर्जुनाश्चैव शिंशुपाः कुटजाः तथा हिन्तालाः तिनिशाश्चैव चूर्णका नीपकास्तथा नील अशोकाश्च सरला अङ्कोलाः पद्मकाः तथा प्रीयमाणैः प्लवङ्गैस्तु सर्वे पर्याकुलीकृताः
द्वाभ्यः तस्मिन् गिरौ रम्याः पल्वलानि तथैव चक्रवाकानुचरिताः कारण्डवनिषेविताः प्लवैः क्रौञ्चैश्च सङ्कीर्णाः वराह मृगसेविताः रुक्षैः तरक्षुभिः सिंहैः शार्दूलैश्च भयावहैः व्यालैश्च बहुभिः भीमैः सेव्यमानाः समन्ततः पद्मैः सौगन्धिकैः पुल्लैः कुमुदैश्च उत्पलैस्तथा वारिजैर्विविधैः पुष्पैः रम्याः तत्र जलाशयाः तस्य सानुषु कूजन्ति नानाद्विजगणाः तथा स्नात्वा पीता उदकानि अत्र जले क्रीडन्ति वानराः अन्योन्यं प्लावयन्ति स्म शैलम् आरुह्य वानराः फलानि अमृतगन्धीनि मूलानि कुसुमानि च बभञ्जुः वानराः तत्र पादपानामुदोत्कटाः द्रोणमात्रप्रमाणानि लम्बमानानि वानराः यैः पिबन्तः स्वस्थाः ते मधुपिङ्गलाः पादपान् अवभञ्जन्तः विकर्षन्तं तथा लताः विदमन्तः गिरिवरान् प्रययुः प्लवगर्षभाः वृक्षेभ्यः अन्ये तु कपयः नदन्तः मधुदर्पिताः अन्ये वृक्षान् प्रपद्यन्ते प्रपिबन्ति अपि च अपरे बभूव वसुधातैस्तु सम्पूर्णा हरिपुङ्गवैः यदा कमलकेदारैः पक्वैः इव वसुन्धरा महेन्द्रम् अथ सम्प्राप्य रामो राजीवलोचनः आरुरोह महाबाहुः शिखरं द्रुमभूषितं ततः शिखरमारुह्य रामः दशरथात्मजः कूर्ममीनसमाकीर्णम् अपश्यत् सलिलाशयं ते सह्यं समतिक्रम्य मलयं च महागिरिम् आसेदुः आनुपूर्वेण समुद्रं भीमनिस्वनम् अवरुह्य जगाम आशु वेलावनम् अनुत्तमं रामो रमयतां श्रेष्ठः स सुग्रीवः स लक्ष्मणः अथ दौत उपलतलां तोयओगैः सहसा उत्थितैः वेलामासाद्य विपुलां रामः वचनमब्रवीत् ये ते वयम् अनुप्राप्ताः सुग्रीव वरुणालयम् इह इदानीं विचिन्त्य सा या नः पूर्वम् उपस्थिता अतः परमतीरो अयं सागरः सरितां पतिः न च अयम् अनुपायेन शक्यः तरितुम् अर्णवः तद् इह एव निवेशः तु मन्त्रः प्रस्तूयतामिह यथा इदं वानरबलं परं अवाप्नुयात् इतीव स महाबाहुः सीताहरणकर्षितः रामः सागरम् आसाद्य वासम् आज्ञापयत्तदा सर्वाः सेना निवेश्यन्तां वेलायां हरिपुङ्गव सम्प्राप्तः मन्त्रकालो नः सागरस्य इह लङ्घने स्वां सेनां समुत्सृज्य मा च कश्चित् कुतः व्रजेत् गच्छन्तु वानराः शूराः ज्ञेयं चन्नं भयं च नः रामस्य वचनं श्रुत्वा सुग्रीवः सकलक्ष्मणः सेनां निवेशयत्तीरे सागरस्य द्रुमायुते विरराज समीपस्थं सागरस्य च तद्बलं पाण्डुजलः श्रीमान् द्वितीय इव सागरः वेलावनम् उपागम्य ततस्ते हरिपुङ्गवाः निविष्टाश्च परं काङ्क्षमाणा महोदधेः तेषां निविशमानानां सैन्यसन्नाह निस्वनः अन्तर्धाय महानादम् अर्णवस्य प्रशुश्रुवे सा वानराणां ध्वजिनी सुग्रीवेण अभिपालिता त्रिधा निविष्टा महती रामस्य अर्थपरा अभवत् सा महार्णवम् आसाद्य हृष्टा वानरवाहिनी वायुवेगसमादूतं पश्यमाना महार्णवं दूरपारम् असम्बादं रक्षोगणनिषेवितं पश्यन्तः वरुण आवासं निषेधुः हरियूतपाः चण्डनक्रग्राह घोरं क्षपादौ दिवसक्षये हसन्तम् इव फेन ओगैः नृत्यन्तम् इव च ऊर्मिभिः चन्द्रोदये समुद्भूतं प्रति चन्द्रसमाकुलं चण्ड अनिलमहाग्राहैः कीर्णं तिमिङ्गिलैः दीप्तभोगैः इव आकीर्णं भुजङ्गैः वरुणालयम् अवगाढं महासत्त्वैः नानाशैलसमाकुलं सुदुर्गं दुर्गमार्गं तम् अगाधम् असुरालयं मकरैः नागभोगैश्च विगाढा वातलोलिताः उत्पेतुश्च निपेतुश्च प्रकृष्टा जलराशयः अग्निचूर्णम् इव आविद्धं भास्वर
अम्बुमहोरगं सुरारिनिलयं घोरं पातालविषयं सदा सागरं च अम्बरप्रख्यम् अम्बरं सागरोपमं सागरं च अम्बरं च इति निर्वेशम् अदृश्यत सम्पृक्तं नभसा अपि अम्बः सम्पृक्तं च नभो अम्बसा तादृग्रूपे स्म दृश्येते तारारत्नसमाकुले समुत्पतितमेघस्य वीचिमालाकुलस्य च विशेषः न द्वयोः आसीत् सागरस्य अम्बरस्य च अन्योन्ये हि अहताः सक्ताः सस्वनुः भीमनिस्वनाः ऊर्मयः सिन्धुराजस्य महाबेरी इव अम्बरे महाबेर्य इव अम्बरे रत्नभोगजलसन्नादं विषक्तम् इव वायुना उत्पतन्तम् इव क्रुद्धं यादो गणसमाकुलं ददृशुस्ते महात्मानः वात आहतजलाशयम् अनिलः उद्धूतम् आकाशे प्रबलान्तम् इव ऊर्मिभिः ततो विस्मयमापन्नाः हरयः ददृशुः स्थिताः भ्रान्त ऊर्मिजालसन्नादं प्रलोलम् इव सागरम् इत्यादि श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे चतुर्थसर्गः सीतारामाभ्यां नमः। पञ्चमसर्गः सा तु नीलेन विधिवत् स्व आरक्षासु समाहिता सागरस्य उत्तरे तीरे साधु सा विनिवेशिता मन्दश्च द्विविधश्च उभौ तत्र वानरपुङ्गवौ विचेरतुश्च तां सेनां रक्षार्थं सर्वतो दिशं निविष्टायां तु सेनायां तीरे नदनदीपतेः पार्श्वस्थं लक्ष्मणं दृष्ट्वा रामः वचनमब्रवीत् शोकश्च किल कालेन गच्छता हि अपगच्छति मम च अपश्यतः कान्ताम् अहनि अहनि वर्धते न मे दुःखं प्रिया दूरे न मे दुःखं हृता इति च एतदेव अनुशोचामि वयः अस्याः हि अतिवर्तते वाहि वात यतः कान्ता तां स्पृष्ट्वा मामपि स्पृश त्वयि मे गात्रसंस्पर्शः चन्द्रे दृष्टिसमागमः तन्मे दहति गात्राणि विषं पीतमिव आशये हा नाथ इति प्रियासा मां क्रियमाणा यदब्रवीत् तद् वियोग इन्दनवता तच्चिन्ता विमल अर्चिषां रात्रिं दिवं शरीरं मे दह्यते मदन अग्निना अवगाह्य अर्णवं स्वप्स्ये सौमित्रे भवता विना एवं च प्रज्वलन् कामः न मां सुप्तं जले दहेत् बहु एतत् कामयानस्य शक्यं एतेन जीवितुं यदहं सा च वामोरुः एकां धरणीम् आश्रितौ केदारस्य इव केदारः स उदकस्य निरूदकः उपस्नेहेन जीवामि जीवन्तीं यशृणोमि तां कदा नु खलु शुश्रोणीं शतपत्राय विजित्य शत्रून् द्रक्ष्यामि स्वीतां स्मितामिव श्रियं कदा सुचारुदन्तोष्ठं तस्याः पद्ममिव आननम् ईषदुन्नाम्य पास्यामि रसायनम् इव आतुरः तौ तस्याः सहितौ पीनौ स्तनौ तालफलोपमौ कदा न खलु सो उत्कम्पौ श्लिष्यन्त्याः मां भजिष्यतः सा नूनम् असित अपाङ्गी रक्षो मध्यगता सती मन्नाता नातहीना इव त्रातारं न अधिगच्छति कथं जनकराजस्य दुहिता मम च प्रिया राक्षसी मध्ये गाशेते स्नुषा दशरथस्य च अविक्षोभ्यानि रक्षांसि सा विदूय उत्पतिष्यति विदूय जलदान्नीलान् शशिलेखा शरत्सु इव स्वभावतनुका नूनं शोकेन अनशनेन च भूयः तनुतरा सीता देशकालविपर्ययात् कदा नु राक्षसेन्द्रस्य निधाय उरसी सायकान् शोकं प्रत्याहरिष्यामि शोकमुत्सृज्य मानसं कदा नु खलु मे साध्वी सीता अमरसुतोपमा स उत्कण्ठा कण्ठम् आलम्ब्य मोक्षयति आनन्दजं जलं कदा शोकम् इमं घोरं मैथिली विप्रयोगजं सहसा विप्रमोक्ष्यामि वासः शुक्ल इतरं यथा एवं विलपतः तस्य तत्र रामस्य धीमतः दिनक्षयात् मन्दवपुः भास्करः अस्तम् उपागमत्
आश्वासितः लक्ष्मणेन रामः सन्ध्याम् उपासत स्मरन् कमलपत्राक्षीं सीतां शोक आकुलीकृतः। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे पञ्चमसर्गः। सीतारामाभ्यां नमः। षष्ठः सर्गः। लङ्कायां तु कृतं कर्म घोरं दृष्ट्वा भयावहं राक्षसेन्द्रः हनुमता शक्रेण इव महात्मना अब्रवीत् राक्षसान् सर्वान् क्रिया किञ्चिदवाङ्मुखः दर्शिता च प्रविष्टा च लङ्का दुष्प्रसहासपुरी तेन वानरमात्रेण दृष्टा सीता च जानकी प्रासादः दर्शितश्चैत्यः प्रवरा राक्षसाः हताः आविला च पुरी लङ्का सर्वा हनुमता कृता किं करिष्यामि भद्रं वः किं वः युक्तमनन्तरम् उच्यतां नः समर्थं यत् कृतं च सुकृतं भवेत् मन्त्रमूलं च विजयं प्रवदन्ति मनस्विनः तस्माद् वैरोचये मन्त्रं रामं प्रति महाबलाः त्रिविधाः पुरुषाः लोके उत्तम अधम मध्यमाः तेषां तु समवेतानां गुणदोषौ वदाम्यहं मन्त्रः त्रिभिः संयुक्तः समर्थैः मन्त्रनिर्णये मित्रैः वापि समानार्थैः बान्धवैरपि वा अधिकैः सहितः मन्त्रयित्वा यः कर्मारम्भान् प्रवर्तयेत् दैवे च कुरुते यत्नं तम् आहुः पुरुषोत्तमम् एकः अर्थं विमृशेत् एकः धर्मे प्रकृते मनः एकः कार्याणि कुरुते तम् आहुः मध्यमं नरं गुणदोषौ न निश्चित्य त्यक्त्वा दैव व्यपाश्रयं करिष्यामीति यः कार्यम् उपेक्षेत् स नर अधमः यथा इमे पुरुषाः नित्यम् उत्तम अधम मध्यमाः एवं मन्त्रो अपि विज्ञेय उत्तम अधम मध्यमः ऐकमत्यम् उपागम्य शास्त्रदृष्टेन चक्षुषा मन्त्रिणः यत्र निरताः तम् आहुः मन्त्रमुत्तमं बह्वीरपि मतिर्गत्वा मन्त्रिणाम् अर्थनिर्णयः पुनः यत्र एकतां प्राप्तः स मन्त्रः मध्यमः स्मृतः अन्योन्य मतिम् आस्ताय यत्र सम्प्रति भाष्यते न च ऐकमत्ये श्रेयो अस्ति मन्त्रः सो अधमः उच्यते तस्मात् सुमन्त्रितं साधु भवन्तः मतिसत्तमाः कार्यं सम्प्रति पद्यन्ताम् एतत् कृत्यं मतं मम वानराणां हि धीराणां सहस्रैः परिवारितः रामो अभ्येति पुरीं लङ्काम् अस्माकम् उपरोधकः तरिष्यति च सुव्यक्तं राघवः सागरं सुखं तरसा युक्तरूपेण स अनुजः स बलानुगः तरसा युक्तरूपेण स अनुजः स बलानुगः समुद्रम् उच्छोषयति वीर्येण अन्यत् करोति वा तस्मिन् एवं विधे कार्ये विरुद्धे वानरैः सह हितं पुरे च सैन्ये च सर्वं सम्मन्त्रयतां मम। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे षष्ठः सर्गः। सीतारामाभ्यां नमः। सप्तमः सर्गः। इत्युक्त्वा राक्षसेन्द्रेण राक्षसाः ते महाबलाः ऊचुः प्राञ्जलयः सर्वे रावणं राक्षसेश्वरं द्विषत्पक्षम् अविज्ञाय नीतिबाह्याः तु अबुद्धयः राजन् परिगशक्ति रिष्टिशूलपट्टिशकुन्तलं सुमहत् नः बलं कस्मात् विषादं भजते भवान् त्वया भोगवतीं गत्वा निर्जिताः पन्नगायुधि कैलासशिखर आवासी यक्षैः बहुभिः आवृतः सुमहत्कथनं कृत्वा वश्यः ते धनदकृतः स महेश्वरसख्येन श्लाघमानः त्वया विभो निर्जितः समरे रोषात् लोकपालः महाबलः विनिपात्य च यक्ष ओगान् विक्षोभ्य विनिगृह्य च त्वया कैलासशिखरात् विमानम् इदम् आहृतं मयेन दानवेन्द्रेण त्वद्भयात् सख्यमिच्छता दुहिता तव भार्यार्थे दत्ता राक्षसपुङ्गव दानवेन्द्रः महाबाहो वीर्योत्सिक्तः दुरासदः विगृह्य वशमानीतः कुम्भीनस्याः सुखावहः निर्जिताः ते महाबाहो नागाः गत्वा रसातलं वासुकिः तक्षकः शङ्खः जटी च वशमाकृताः अक्षया बलवन्तश्च शूरा लब्धवराः पुनः त्वया संवत्सरं युद्ध्वा समरे दानवा विभो स्वबलं समुपाश्रित्य नीता वशम् अरिन्दम मायाश्च अधिगताः तत्र बह्व्यः वै राक्षसाधिप शूराश्च बलवन्तश्च वरुणस्य सुतारणे निर्जिताः ते महाभाग चतुर्विध बलानुगाः मृत्युदण्डमहाग्राहं शाल्मलीद्रुममण्डितं कालपाशमहावीचिं यम किङ्करपन्नगं महाज्वरेण दुर्दशं यमलोकमहार्णवम् अवगाह्य त्वया राजन् यमस्य बलसागरं जयश्च विपुलः प्राप्तः मृत्युश्च प्रतिषेधितः
सुयुद्धेन च ते सर्वे लोकः तत्र सुतोषिताः क्षत्रियैः बहुभिः वीरैः शक्रतुल्यपराक्रमैः आसीद् वसुमती पूर्णा महद्भिः इव पादपैः तेषां वीर्यगुण उत्साहैः न समो राघवो रणे प्रसह्यते त्वया राजन् हताः समरदुर्जयाः तिष्ठ वा किं महाराज श्रमेण तव वानरान् अयम् एकः महाबाहुः इन्द्रजित् शपयिष्यति अनेन च महाराज माहेश्वरम् अनुत्तमम् इष्ट्वा यज्ञं वरो लब्धः लोके परमदुर्लभः शक्तितोमरमीनं च विनिकीर्ण आन्त्रशैवलं गजकच्छपसंवादम् अश्वमण्डूकसङ्कुलं रुद्रादित्य महाग्राहं मरुद्वसु महाउरगं रथ अश्वगज तोयवोगं पदाति पुलिनं महत् अनेन हि समासाद्य देवानां बलसागरं गृहीतः दैवतपतिः लङ्कां चापि प्रवेशितः पितामहनियोगाच्च मुक्तः शम्बरवृत्रः गत स्त्रीविष्टपं राजन् सर्वदेव नमस्कृतः तमेव त्वं महाराज विसृज इन्द्रजितं सुतं यावत् वानरसेनां तां स रामां नयति क्षयं राजन् आपदयुक्तेयम् आगता प्राकृताज्जनात् हृदि नैव त्वया कार्या त्वं वदिष्यसि राघवम् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे सप्तमः सर्गः सीतारामाभ्यां नमः। अष्टमः सर्गः ततो नीलाम्बुदप्रख्यः प्रहस्तः नाम राक्षसः अब्रवीत् प्राञ्जलिर्वाक्यं शूरः सेनापतिस्तदा देवदानवगन्धर्वाः पिशाचपतगौरगाः सर्वे दर्शयितुं शक्याः किं पुनर्मानवौ रणे सर्वे प्रमत्ताः विश्वस्ताः वञ्चिताः स्म हनुमता न हि मे जीवितः गच्छेत् जीवन् स वनगोचरः सर्वां सागरपर्यन्तां स शैलवनकाननां करोमि वानरां भूमिम् आज्ञापयतु मां भवान् रक्षां चैव विदास्यामि वानरात् रजनीचर न आगमिष्यति ते दुःखं किञ्चित् आत्म अपराधजम् अब्रवीत् सुसंस्कृतः दुर्मुखः नाम राक्षसः इदं न क्षमणीयं हि सर्वेषां नः प्रदर्शनम् अयं परिभवः भूयः पुरस्य अन्तःपुरस्य च श्रीमतः राक्षसेन्द्रस्य वानरेण प्रदर्शनम् अस्मिन् मुहूर्ते गत्वा एकः निवर्तयिष्यामि वानरान् प्रविष्टान् सागरं भीमम् अम्बरं वा रसातलं ततो अब्रवीसु संक्रुद्धः वज्रदंष्ट्रः महाबलः प्रगृह्य परिगं घोरं मांसशोणितरूषितं किं नः हनुमता कार्यं कृपणेन तपस्विना रामे तिष्ठति सुदुर्दर्शे सुग्रीवे अपि सलक्ष्मणे अद्य रामं स सुग्रीवं परिगेण सलक्ष्मणम् आगमिष्यामि हत्वा एकः विक्षोभ्य हरिवाहिनीम् इदं मम अपरं वाक्यं शृणु राजन् यद् इच्छसि उपायकुशलः हि एव जयेत् शत्रून् अतन्द्रितः कामरूपधराः शूराः सुभीमाः भीमदर्शनाः राक्षसा वा सहस्राणि राक्षसाधिपनिश्चिताः काकुस्थम् उपसंगम्य बिभ्रतः मानुषं बभुः सर्वे हि असम्भ्रमाः भूत्वा ब्रुवन्तु रघुसत्तमं प्रेषिता भरतेन एव भ्रात्रा तव यवीयसा स हि सेनां समुत्थाप्य क्षिप्रमेव उपयास्यति ततो वयम् इतः तूर्णं शूलशक्तिगदाधराः चापबाण असिहस्ताश्च त्वरिताः तत्र यामहे आकाशे गणशः स्थित्वा हत्वा तां हरिवाहिनीम् अश्मशस्त्रमहावृष्ट्या प्रापयाम यमक्षयम् एवं चेत् उपसर्पेताम् अनयं रामलक्ष्मणौ अवश्यम् अपनीतेन जगताम् एव जीवितम् कौम्भकर्णिः ततो वीरः निकुम्भः नाम वीर्यवान् अब्रवीत् परमक्रुद्धः रावणं लोकरावणं सर्वे भवन्तः तिष्ठन्तु महाराजेन सङ्गताः अहमेकः हनिष्यामि राघवं सहलक्ष्मणं सुग्रीवं स हनुमन्तं सर्वांश्चैव अत्र वानरान् ततो हनुः नाम राक्षसः पर्वतोपमः क्रुद्धः परिलिहन् सृक्कां जिह्वया वाक्यमब्रवीत् स्वैरं कुर्वन्तु कार्याणि भवन्तः विगतज्वराः एकः अहं भक्षयिष्यामि तां सर्वान् हरिवाहिनीं स्वस्थाः क्रीडन्तु निश्चिन्ताः पिबन्तु मधुवारुणीम् अहमेकः वदिष्यामि सुग्रीवं सहलक्ष्मणं स अङ्गदं च हनुमन्तं सर्वांश्चैव अत्र वानरान्
इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे अष्टमः सर्गः। सीतारामाभ्यां नमः। नवमः सर्गः। ततो निकुम्भः रभसः सूर्यशत्रुः महाबलः सुप्तघ्नः यज्ञकोपश्च महापार्श्व महोदरौ अग्निकेतुश्च दुर्दर्शः रश्मिकेतुश्च राक्षसः इन्द्रजिच्च महातेजा बलवान् रावणात्मजः प्रहस्तो अथ विरूपाक्षो वज्रदंष्ट्रः महाबलः दुर्राक्षश्च अतिकायश्च दुर्मुखश्चैव राक्षसः परिगान् पट्टिशान् शूलान् प्रासान् शक्तिपरश्वदान् चापानि च सुबाणानि खड्गांश्च विपुला अम्बुबान् प्रगृह्य परमक्रुद्धाः समुत्पत्य च राक्षसाः अब्रुवन् रावणं सर्वे प्रदीप्ता इव तेजसा अद्य रामं वदिष्यामः सुग्रीवं च सह लक्ष्मणं कृपणं च हनुमन्तं लङ्का येन प्रदर्शिता तान् गृहीत आयुधान् सर्वान् वारयित्वा विभीषणः अब्रवीत् प्राञ्जलिः वाक्यं पुनः प्रत्युपवेश्य तान् अपि उपायैः त्रिभिः तात यो अर्थः प्राप्तुं न शक्यते तस्य विक्रमकालान् स्थान् युक्तान् आहुः मनीषिणः प्रमत्तेषु अभियुक्तेषु दैवेन प्रहतेषु च विक्रमः तात सिद्ध्यन्ति परीक्ष्य विधिना कृताः अप्रमत्तं कथं तं तो विजिगीषुं बले स्थितं जितरोषं दुरादर्शं तं दर्शयितुम् इच्छत समुद्रं लङ्घयित्वा तु घोरं नदनदीपतिं गतिं हनुमतः लोके को विद्या तर्कयेत वा बलानि अपरिमेयानि वीर्याणि च निशाचराः परेषां सहसा अवज्ञा न कर्तव्या कथञ्चन किं च राक्षसराजस्य रामेण अपकृतं पुरा आजहार जनस्थानात् यस्य भार्या यशस्विनः करः यदि अतिवृत्तस्तु स रामेण हतोरणे अवश्यं प्राणिनां प्राणाः रक्षितव्या यथा बलम् एतत् निमित्तं वैदेही भयं नः सुमहद्भवेत् आहृता सा त्याज्या कलहार्ते कृतेनु किं न तु क्षमं वीर्यवता तेन धर्मानुवर्तिना वैरं निरर्थकं कर्तुं दीप्ताय दीयताम् अस्य मैथिली यावत् न स गजां स अश्वां बहुरत्नसमाकुलां पुरीं धारयते बाणैः दीयताम् अस्य मैथिली यावत् सुघोरा महती दुर्दर्शा हरिवाहिनी न अवस्कन्दन्ति नः लङ्कां तावत् सीता प्रतीयतां विनश्येत् हि पुरी लङ्का शूराः सर्वे च राक्षसाः रामस्य दयिता पत्नी न स्वयं यदि दीयते प्रसादये त्वां बन्धुत्वात् कुरुष्व वचनं मम हितं तथ्यं तु अहं ब्रूमि दीयताम् अस्य मैथिली पुरा शरत् सूर्यमरीचि सन्निभान् नवाग्रपुङ्गान् सुदृढान् नृपात्मजः सृजति अमोघान् विशिकान् वदायते प्रदीयतां दाशरथाय मैथिली त्यज आशुकोपं सुखधर्मनाशनं भजस्व धर्मं रतिकीर्तिवर्धनं प्रसीद जीवेम स पुत्रबान्धवाः प्रदीयतां दाशरथाय मैथिली विभीषणवचः श्रुत्वा रावणो राक्षसेश्वरः विसर्जयित्वा तान् सर्वान् प्रविवेश स्वकं गृहम् इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे नवमः सर्गः। सीतारामाभ्यां नमः। दशमः सर्गः। ततः प्रत्युषसी प्राप्ते प्राप्तधर्मार्थनिश्चयः राक्षसाधिपतेः भीष्म भीमकर्मा विभीषणः शैलाग्रचयसङ्काशं शैलशृङ्गमिव उन्नतं स विभक्तमहाकक्षं महाजनपरिग्रहं मतिमद्भिः महा अमात्रैः अनुरक्तैः अधिष्ठितं राक्षसैः आप्तपर्याप्तैः सर्वतः परिरक्षितं मत्तमादङ्गनिश्वासैः व्याकुलीकृतमारुतं शङ्खघोष महाघोषं तूर्य संवादनादितं प्रमदाजनसंवादं प्रजल्पितमहापथं तप्तकाञ्चन निर्यूहं भूषणोत्तमभूषितं गन्धवर्णामिव आवासम् आलयं मरुतामिव रत्नसञ्चयसंवादं भवनं भोगिनामिव तं महा अभ्रम् इव आदित्यः तेजो विस्तृत रश्मिवान् अग्रजस्य आलयं वीरः प्रविवेश महाद्युतिः पुण्य अहघोषांश्च वेदविद्भिः उदाहृतान् शुश्राव सुमहातेजा भ्रातुर्विजयशंसितान् पूजितान् दधिपात्रैश्च सर्पिभिः सुमनो अक्षतैः
मन्त्रवेदविदो विप्रान् ददर्श स महाबलः स पूज्यमानः रक्षोभिः दीप्यमानं स्वतेजसा आसनस्थं महाबाहुः ववन्दे धनदानुजं स राजदृष्टिसम्पन्नम् आसनं हेमभूषितं जगाम समुदाचारं प्रयुज्य आचारकोविदः स रावणं महात्मानं विजने मन्त्रिसन्निधौ उवाच हितमत्यर्थं वचनं हेतुनिश्चितं प्रसाद्य भ्रातरं ज्येष्ठं सान्त्वेन उपस्थितक्रमः देशकाल अर्थसंवादी दृष्टलोकपरावरः यदा प्रभृति वैदेही सम्प्राप्ता इह परन्तप तदा प्रभृति दृश्यन्ते निमित्तानि अशुभानिनः स स्फुलिङ्गः स धूमार्चिः स धूमकलुषोदयः मन्त्रसन्दुक्षितः अपि अग्निः न सम्यक् अभिवर्धते अग्निशालासु तथा ब्रह्मस्थलीषु च सरीसृपाणि दृश्यन्ते हव्येषु च पिपीलिकाः गवां पयांसि स्कन्नानि विमदावरकुञ्जराः दीनम् अश्वाः प्रहेषन्ते नवग्रास अभिनन्दिनः कर उष्ट्र अश्वतराराजन् भिन्नरोमाः स्रवन्ति च न स्वभावे अवतिष्ठन्ते विधानैः अपि चिन्तिताः वायसाः सङ्घर्षः क्रूराः व्याहरन्ति समन्ततः समवेताश्च दृश्यन्ते विमान अग्रेषु सङ्घर्षः गृध्राश्च परिलीयन्ते पुरीम् उपरि पिण्डिताः उपपन्नाश्च सन्ध्ये द्वे व्याहरन्ति अशिवं शिवाः क्रव्यादानां मृगाणां च पुरीद्वारेषु सङ्घर्षः श्रूयन्ते विपुला घोषाः स विस्फूर्जितनिस्वनाः तदेवं प्रसुप्ते कार्ये प्रायश्चित्तम् इदं क्षमं रोचये वीरवैदेही राघवाय प्रदीयताम् इदं च यदि वा मोहात् लोभात् वा व्याकृतं मया तत्रापि च महाराज न दोषं कर्तुम् अर्हसि अयं हि दोषः सर्वस्य जनस्य अस्य उपलक्ष्यते रक्षसां राक्षसीनां च पुरस्य अन्तःपुरस्य च प्रापणे च अस्य मन्त्रस्य निवृत्ताः सर्वमन्त्रिणः अवश्यं च मया वाच्यं यद्दृष्टम् अथवा श्रुतं सम्प्रदार्य यथा न्यायं तद्भवान् कर्तुमर्हति इति स्वमन्त्रिणां मध्ये भ्रातरमूचिवान् रावणं राक्षसां श्रेष्ठं पथ्यम् एतद्विभीषणः हितं महार्तं मृदुहेतुसंहितं व्यतीतकालायति सम्प्रतिक्षमं निशम्य तद्वाक्यम् उपस्थितज्वरः प्रसङ्गवान् उत्तरम् एतत् अब्रवीत् भयं न पश्यामि कुतश्चित् अपि अहं न राघवः प्राप्स्यति जातु मैथिली सुरैः सह इन्द्रैः अपि सङ्गरे कथं मम अग्रतः स्थास्यति लक्ष्मण अग्रजः इत्येवमुक्त्वा सुरसैन्यनाशनः महाबलः संयति चण्डविक्रमः दशाननः भ्रातरम् आप्तवादिनं विसर्जयामास तदा विभीषणम् इतिहासः श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 10 सर्गः सीतारामाभ्यां नमः।